వెంకటేశాయ శ్రీవారి అనుగ్రహంతో సకల ప్రపంచ మానవాళి సంక్షేమం కొరకు శ్రీవారి సన్నిధానంలో సకల కార్య సిద్ధికి శ్రీమద్ రామాయణ పారాయణ అనేటటువంటి జ్ఞాన యజ్ఞాన్ని నిర్వహిస్తూ ఉన్నాం. ఈ రోజున భూత ప్రేత పిశాచాది బాధ నివృత్తి కొరకు సుందరకాండలోని 3వ సర్గ పారాయణ చేయాలి. ఆ పారాయణ చేయవలసిన కాలం సాయంకాలము అని సంప్రదాయంలో మనకు తెలియపరచి ఉన్నారు. కనుక ఆ పారాయణ ఈరోజు సాయంత్రం 7 గంటలకి మనమందరం కూడా చేసుకుందాం. ఆ పారాయణకు పూర్వం పూజ చేసి శ్రీవారికి చక్కెర పొంగలి నైవేద్యం చేయాలి. ఇకపోతే మనం మాస దీక్షతో ప్రతిరోజు కూడాను జన్మాంతరమందు ఇహ ఈ జన్మ ఎందు కూడాను ఇహ జన్మని జన్మాంతరేచ సకల సౌఖ్య ప్రాప్త్యర్థము అని యుద్ధకాండలోని శ్రీరామ పట్టాభిషేక సర్గ పారాయణ 30 రోజులు చేయాలనే నియమంతో ప్రతిరోజు ప్రాతకాలంలో చేస్తున్నాం. కాబట్టి ఇప్పుడు ఆ సర్గ మాత్రం చేసి సాయంత్రం వరకు ఉపవాస దీక్షతో ఉండి సాయంకాలం 7 గంటలకి ఆ సుందరకాండలోని 3వ సర్గ పారాయణం చేసుకుందాం. తద్వారా ప్రపంచంలో ఎవరికి ఏ విధమైనటువంటి భూత ప్రతిపిశాచాది బాధలు రాకూడదు, మానవులు ఎవరు కూడా అటువంటి స్వభావములు కలవారుగా ఉండకూడదు, వేద విరుద్ధమైనటువంటి ధర్మ విరుద్ధమైనటువంటి సంప్రదాయ విరుద్ధమైనటువంటి పెద్దల మాటలు వినకపోవటం అటువంటివే భూత ప్రతిపిశాచాది బాధలు. అంటే అర్ధరాత్రి అయినాక ఆహారం తీసుకోవటం, ఏదో ఇంకా తాగటం, అటువంటి పనులన్నీ దుశ్చర్యలన్నీ కూడా భూత ప్రేత పిశాచాది స్వరూపాలుగా శాస్త్రంలో చెప్పబడతాయి. తద్వారా వాళ్ళకి అనర్థం, ప్రపంచానికి అనర్థం. కాబట్టి అటువంటి అనర్థములేమీ లేకుండా ఎవరికి ఏ విధమైనటువంటి ఆ దోషములు లేకుండా ఉండేదానికి శ్రీవారిని ప్రార్థిస్తూ మనమందరం కూడా సాయంత్రం ఆ పారాయణ చేద్దాం. ఈ రోజున ప్రాతకాలంలో యుద్ధకాండలోని శ్రీవరామ పట్టాభిషేక సర్గ పారాయణ సంకల్పపూర్వకంగా చేసి శ్రీవారిని ప్రార్థన చేద్దాం. ఓం నమో వెంకటేశాయ. అథ సంకల్ప శ్రీమదఖిలాండ కోటి బ్రహ్మాండ నాయకస్య శ్రీ పద్మావతీ జానే శ్రీ వెంకటేశ్వర పరబ్రహ్మణః రూపాంతరభూతస్య శ్రీరామచంద్ర ప్రభో అనుగ్రహేణ అస్మిన్ సర్వజగదుపద్రవకాలే ప్రపంచశాంత్యర్థం అతిశీఘ్రమేవ విశోచికాగ్నిమే వినాశనార్థం సర్వప్రపంచస్య విశిష్య భారతదేశస్య ఉత్తరోత్తర శుభ సంపత్ సమృద్ధ్యర్థం దేశస్యాస్య శత్రుదురాక్రమణ ఆర్థికమాంద్య ప్రజాకల్లోలాది సర్వపీడా నివృత్త్యర్థం ఏతద్దేశస్థిత సర్వజనేషు సౌమనస్య సాదరభావనా సిద్ధ్యర్థం హిందూధర్మాభిధానస్య సనాతన ఆర్షధర్మస్య సర్వోన్నతి సిద్ధ్యర్థం తద్ధర్మ ప్రతికూలతా పరిహారార్థం వైరక్షయార్థం గోసంరక్షణార్థం చ విశేషతః ఏతాదృశ జగత్కళ్యాణకర కార్యక్రమ నిర్వహణశీలస్య శ్రీమత్ తిరుమల తిరుపతి దేవస్థానస్య సర్వతోముఖాభివృద్ధ్యర్థం అక్షరలక్షాత్మక సీతా లక్ష్మణ హనుమత్ సమేత శ్రీరామ మూల మంత్రానుష్ఠాన
तर्पण होम पूर्वकम् इह जन्मनि जन्मांतरे च सकल सुख प्राप्त्यर्थम् श्रीमद्वाल्मीकि रामायणांतर्गते युद्धकांडे श्रीराम पट्टाभिषेको नाम एकत्रिंशदुत्तरशतसर्गपारायणम् तथा श्रीयोगवासिष्ठे उत्पत्ति प्रकरणे एकोनसप्ततितमः सर्गपारायणम् च आचार्यमुखेन अन्योन्यसाहाय्येन लोककल्याणार्थम् करिष्यामहे श्रीरामप्रार्थना रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः श्री आञ्जनेय प्रार्थना गोष्पदीकृतवाराशिम् मशकीकृतराक्षसम् रामायण महामाला रत्नं वन्दे नीलात्मजम् श्रीवाल्मीकि प्रार्थना कूयन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखा वन्दे वाल्मीकि कोकिलम् श्रीरामचन्द्र परब्रह्मणे नमः अथ श्रीमद् रामायणे आदिकाव्ये युद्धकाण्डे एकत्रिंशदुत्तरशततमः सर्गः रामभद्रमहेश्वास रघुवीरनृपोत्तम भोदशास्यान्तकास्माकम् रक्षां देहि श्रियञ्च ते शिरस्यञ्जलिमाधाय कैकेय्यानन्दवर्धनः बभाषे भरतो ज्येष्ठम् रामं सत्यपराक्रमम् शिरस्यञ्जलिमाधाय कैकेय्यानन्दवर्धनः बभाषे भरतो ज्येष्ठम् रामं सत्यपराक्रमम् पूजिता मामिका माता दत्तं राज्यमिदं मम तद्ददामि पुनस्तुभ्यम् यथा त्वमददा मम धुरमेकाकिनान्यस्ता ऋषभेण बलीयसा किशोरवद्गुरुं भारम् नवोढुमहमुत्सहे वारिवेगेन महता भिन्नस्येतुरिवक्षरन् दुर्बन्धनमिदं मन्ये राज्यच्छिद्रमसंहृतम् गतिं खर इवाश्वस्य हंसस्येव च वायसः नान्वेतुमुत्सहे राम तव मार्गमरिन्दम यथा चारोपितो वृक्षः जातश्चान्तर्निवेशने महांश्च सुदुरारोहः महास्कन्धप्रशाखवान् शीर्येत पुष्पितो भूत्वा न फलानि प्रदर्शयन् तस्य नानुभवेदर्थम्
यस्य हेतो सरोप्यते एषो पमा महाबाहो त्वदर्थं वेत्तुमर्हसि यद्यस्मान् मनुजेन्द्रत्वं भक्तान् भृत्यान्न शाधिः जगदद्याभिषिक्तं त्वाम् अनुपश्यतु सर्वतः प्रतपन्तमिवादित्यं मध्याह्नेरीप्ततेजसं तूर्यसङ्घातनिर्घोषैः काञ्चीनूपुरनिःस्वनैः मधुरैर्गीतशब्दैश्च प्रतिबुध्यस्व राघव यावदावर्तते चक्रम् यावती च वसुन्धरा तावत्त्वमिह सर्वस्य स्वामित्वमनुवर्तय भरतस्य वचः श्रुत्वा रामः परपुरञ्जयः तथेति प्रतिजग्राह निशसादासने शुभे ततः शत्रुघ्नवचनात् निपुणाश्मश्रुवर्धकाः सुखहस्ताः सुशीघ्राश्च राघवं पर्युपासत पूर्वं तु भरते स्नाते लक्ष्मणे च महाबले सुग्रीवे वानरेन्द्रे च राक्षसेन्द्रे विभीषणे विशोधितजटस्नातः चित्रमाल्यानुलेपनः महार्हवसनो रामः तस्थौ तत्र श्रिया ज्वलन् प्रतिकर्म च रामस्य कारयामास वीर्यवान् लक्ष्मणस्य च लक्ष्मीवान् इक्ष्वाकुकुलवर्धनः प्रतिकर्म च सीतायाः सर्वा दशरथस्त्रियः आत्मनैव तदा चक्रुः मनस्विन्यो मनोहरं ततो वानरपत्नीनां सर्वासामेव शोभनम् चकारयत्नात् कौसल्या प्रहृष्टा पुत्रलालसा ततः शत्रुघ्नवचनात् सुमन्त्रो नाम सारथिः योजयित्वाभिचक्राम रथं सर्वाङ्गशोभनम् अर्कमण्डलसङ्काशम् दिव्यं दृष्ट्वा रथोत्तमम् आरुरोह महाबाहुः रामः सत्यपराक्रमः सुग्रीवो हनुमांश्चैव महेन्द्रसदृशद्युती स्नातौ दिव्यनिभैर्वस्त्रैः जग्मतुः शुभकुण्डलौ वराभरणसम्पन्नाः ययुस्ताः शुभकुण्डलाः सुग्रीवपत्न्यः सीता च द्रष्टुं नगरमुत्सुकाः अयोध्यायां तु सचिवाः राज्ञो दशरथस्य ये पुरोहितं पुरस्कृत्य मन्त्रयामासुरर्थवतो अशोको विजयश्चैव सुमन्त्रश्चैव सङ्गताः
मन्त्रयन् राम वृद्ध्यर्थम् रुध्यर्थम् नगरस्य च सर्वमेवाभिषेकार्थम् जयार्हस्य महात्मनः कर्तुमर्हत रामस्य यद्यन्मङ्गलपूर्वकम् इति ते मन्त्रिणः सर्वे सन्निश्यतु पुरोहितम् नगरान् निर्ययुस्तूर्णम् रामदर्शनबुद्धयः हरियुक्तम् सहस्राक्षः रथमिन्द्र इवानघः प्रययौ रथमास्थाय रामो नगरमुत्तमम् जग्राह भरतो लक्ष्मीन् शत्रुघ्नश्छत्रमाददे लक्ष्मणो व्यजनन्तस्य मूर्ध्नि सम्पर्यवीजयतो श्वेतम् च बालम् व्यजनम् जग्राह पुरतस्थितः अपरम् चन्द्रसङ्काशम् राक्षसेन्द्रो विभीषणः ऋषिसङ्घैस्तदाकाशे देवैश्च समरुद्गणैः सूयमानस्य रामस्य शुश्रुवे मधुरध्वनिः ततः शत्रुञ्जयम् नाम कुञ्जरम् पर्वतोपमम् आरुरोह महातेजाः सुग्रीवः प्लवकर्षभः नवनागसहस्राणि ययुरास्थाय वानराः मानुषम् विग्रहम् कृत्वा सर्वाभरणभूषिताः शङ्खशब्दप्रणादैश्च दुन्दुभीणाञ्च निःस्वनैः प्रययौ पुरुषव्याघ्रः ताम् पुरीम् हर्म्यमालिनीम् ददृशुस्ते समायान्तम् राघवम् सपुरःसरम् विराजमानम् वपुषा रथेनातिरथम् तदा देवर्धयित्वा काकुत्स्थम् रामेण प्रतिनन्दिताः अनुजग्मुर्महात्मानम् भ्रातृभिः परिवारितम् अमात्यैर्ब्राह्मणैश्चैव तथा प्रकृतिभिर्मृतः श्रिया विरुरुचे रामः नक्षत्रैरिव चन्द्रमाः सपुरोगामिभिस्तूर्यैः तालस्वस्तिकपाणिभिः प्रव्याहरद्भिर्मुदितैः मङ्गलानि ययौ वृतः अक्षतम् जातरूपम् च गावः कन्यास्तथा द्विजाः नरा मोदकहस्ताश्च रामस्य पुरतो ययुः सख्यम् च रामः सुग्रीवे प्रभावम् चानिलात्मजे वानराणाम् च तत्कर्म राक्षसानाम् च तद्बलम् विभीषणस्य संयोगम् आचचक्षे च मन्त्रिणाम् श्रुत्वा तु विस्मयम् जग्मुः अयोध्यापुरवासिनः
द्युतिमाने तदाख्याय रामो वानरसंमृतः हृष्टपुष्टजनाकीर्णम् अयोध्यां प्रविवेशः ततो ह्यभ्युच्छ्रयन् पौराः पताकास्ते गृहे गृहे ऐक्ष्वाकाद्धुषितं रम्यम् आससादपितर्गृहम् अथाब्रवीद्राजसुतः भरतं धर्मिणां वरम् अर्थोपहितया वाचा मधुरं रघुनन्दनः पितर्भवनमासाद्य प्रविश्य च महात्मनः कौसल्याञ्च सुमित्राञ्च कैकेयीमभिवाद्य च यच्च मद्भवनं श्रेष्ठम् साशोकवनिकं महतो मुक्ता वैरोर्यसङ्कीर्णम् सुग्रीवाय निवेदया तस्य तद्वचनं श्रुत्वा भरतः सत्यविक्रमः पाणौ गृहीत्वा सुग्रीवं प्रविवेशतमालयम् ततस्तैलप्रदीपांश्च पर्यङ्कास्तरणानि च गृहीत्वा विविशुः क्षिप्रम् शत्रुघ्नेन प्रचोदिताः उवाच च महातेजाः सुग्रीवं राघवानुजः अभिषेकाय रामस्य दूतानाज्ञापय प्रभो सौवर्णान् वानरेन्द्राणाम् चतुर्णां चतुरो घटान् ददौ क्षिप्रं स सुग्रीवः सर्वरत्नविभूषितान् यथा प्रत्योषसमये चतुर्णां सागराम्भसाम् पूर्णैर्घटैः प्रतीक्षध्वम् तथा कुरुत वानराः एवमुक्ता महात्मानः वानरावारणोपमाः उत्पेतुर्गगनं शीघ्रम् गरुड इव शीघ्रगाः जाम्बवांश्च हनुमांश्च वेगदर्शी च वानराः वृषभश्चैव कलशान् जलपूर्णानथानयन् नरीशतानां पञ्चानां जलं कुम्भेषु चाहरन् पूर्वात् समुद्रात् कलशम् जलपूर्णमथानयतु सुषेणः सत्त्वसम्पन्नः सर्वरत्नविभूषितम् वृषभो दक्षिणात्तोर्णम् समुद्राज्जलमाहरतो रक्तचन्दनशाखाभिः संवृतं काञ्चनं घटम् गवयः पश्चिमात्तोऽयम् आजहारमहार्णवात् रत्नकुम्भेन महता शीतं मारुतविक्रमः उत्तराच्च जलं शीघ्रम् गरुडानिलविक्रमः आजहारसधर्मात्मा
नलः सर्वगुणान्वितः ततस्तैर्वानरश्रेष्ठैः आनीतं प्रेक्ष्य तज्जलम् अभिषेकाय रामस्य शत्रुघ्नः सचिवैः सह पुरोहिताय श्रेष्ठाय सुहृद्भ्यश्चन्यवेदयतो श्रीरामस्य पट्टाभिषेकमहोत्सवघट्टः ततः सप्रयतो वृद्धः वसिष्ठो ब्राह्मणैः सह रामं रत्नमये पीठे सह सीतं न्यवेशयतो वसिष्ठो वामदेवश्च जाबालिरथकाश्यपः कात्यायनः सुयज्ञश्च गौतमो विजयस्तथा अभ्यषिञ्चन्नरव्याघ्रम् प्रसन्नेन सुगन्धिना सलिलेन सहस्राक्षम् वसवो वासवै यथा ऋत्विग्भिर्ब्राह्मणैः पूर्वम् कन्याभिर्मन्त्रिभिस्तथा योगैश्चैवाभ्यषिञ्चंसे सम्प्रहृष्टाः सनैगमैः सर्वौषधिरसैर्दिव्यैः दैवतैर्नभसि स्थितैः चतुर्भिर्लोकपालैश्च सर्वैर्देवैश्च सङ्गतैः ब्रह्मणा निर्मितं पूर्वम् किरीटं रत्नशोभितम् अभिषिक्तः पुरायेन मनुस्तं दीप्ततेजसम् तस्यान्ववाये राजानः क्रमाद्येनाभिषेचिताः सभायां हेमक्लुप्तायां शोभितायां महाजनैः रत्नैर्नानाविधैश्चैव चित्रितायां सुशोभनैः नानारत्नमये पीठे कल्पयित्वा यथाविधि किरीटेन ततः पश्चात् वसिष्ठेन महात्मना ऋत्विग्भिर्भूषणैश्चैव समयोक्ष्यत राघवः क्षत्रं तु तस्य जग्राह शत्रुघ्नः पाण्डुरं शुभम् श्वेतं च वालव्यजनम् सुग्रीवो वानरेश्वरः अपरं चन्द्रसङ्काशम् राक्षसेन्द्रो विभीषणः मालां ज्वलन्तीं वपुषा काञ्चनीं शतपुष्करां राघवाय ददौ वायुः वासवेन प्रचोदितः सर्वरत्नसमायुक्तम् मणिरत्नविभूषितम् मुक्ताहारं नरेन्द्राय ददौ शक्रप्रचोदितः प्रजगुर्देवगन्धर्वाः नृतश्चाप्सरोगणाः अभिषेके तदर्हस्य तदा रामस्य धीमतः भूमिः सस्यवती चैव फलवन्तश्च पादपाः
गंधवन्ति च पुष्पाणि बभूवो राघवोत्सवे सहस्रशतमश्वानां धेनूनां च गवां तथा ददौ शतं वृषां पूर्वं द्विजेभ्यो मनुजर्षभः त्रिंशत्कोटिर्हिरण्यस्य ब्राह्मणेभ्यो ददौ पुनः नानाभरणवस्त्राणि महार्हाणि च राघवः अर्करश्मिप्रतीकाशां काञ्चनीं मणिविग्रहां सुग्रीवाय स्रजं दिव्यां प्रायच्छन्मनुजर्षभः वैरोर्यमणिचित्रे च वज्ररत्नविभूषिते वालिपुत्राय धृतिमान् अङ्गदायाङ्गदे ददौ मणिप्रवरदुष्टं च मुक्ताहारमनुत्तमम् सीतायै प्रददौ रामः चन्द्ररश्मिसमप्रभम् अरदेवाससी दिव्ये शुभान्याभरणानि च अवेक्षमाणा वैदेही प्रददौ वायुसूनवे अवमुच्यात्मनः कण्ठात् हारं जनकनन्दिनी अवैक्षत हरीन् सर्वान् भर्तारं च मुहुर्मुहुः तामिङ्गितज्ञः सम्प्रेक्ष्य बभाषे जनकात्मजाम् प्रदेहि सुभगे हारम् यस्य तुष्टासि भामिनी तेजोधृतिर्यशोदाक्ष्यम् सामर्थ्यम् विनयो नयः पौरुषम् विक्रमो बुद्धिः यस्मिन्नेतानि सर्वशः ददौ सा वायुपुत्राय संहारमसिते क्षणा हनुमांस्तेन हारेण शुशुभे वानरर्षभः चन्द्रांशुचय गौरेण श्वेताभ्रेण यथा चलः ततो द्विविधमैन्द्राभ्याम् नीलाय च परन्तपः सर्वान् कामगुणान् वीक्ष्य प्रददौ वसुधाधिपः सर्ववानरवृद्धाश्च ये चान्ये वानरेश्वराः वासोभिर्भूषणैश्चैव यथार्हम् प्रतिपूजिताः विभीषणोऽथ सुग्रीवः हनुमाञ्जाम्बवांस्तथा सर्ववानरमुख्याश्च रामेणाक्लिष्टकर्मणा यथार्हम् पूजिताः सर्वैः कामैरत्नैश्च पुष्कलैः प्रहृष्टमनसः सर्वे जग्मुरेव यथा गतम् नत्वा सर्वे महात्मानम् ततस्ते प्लवगर्षभाः विसृष्टाः पार्थिवेन्द्रेण किष्किन्धामभ्युपागमन्
सुग्रीवो वानरश्रेष्ठः दृष्ट्वा रामाभिषेचनम् पूजितश्चैव रामेण किष्किन्धां प्राविशत् पुरीं विभीषणोऽपि धर्मात्मा सहतैर्नैरृतर्षभैः लब्ध्वा कुलधनं राजा लङ्कां प्रायाद्विभीषणः स राज्यमखिलं शासन् निहतारिर्महायशाः राघवः परमोदारः शशास परया मृदा उवाच लक्ष्मणं रामः धर्मज्ञं धर्मवत्सलः आतिष्ठ धर्मज्ञमया सहेम गां पूर्वराजाध्युषितां बलेन तुल्यं मया त्वं पितृभिर्धृताय तां यौवराज्ये धुरमुद्वहस्व सर्वात्मना पर्यनुनीयमानः यदा न सौमित्रिरुपैर्योगम् नियुज्यमानोऽपि च यौवराज्ये ततोऽभ्यषिञ्चद्भरतं महात्मा पौण्डरीकाश्वमेधाभ्याम् वाजपेयेन चासकृतो अन्यैश्च विविधैर्यज्ञैः अयजत् पार्थिवर्षभः राज्यं दशसहस्राणि प्राप्य वर्षाणि राघवः शताश्वमेधानाजक्रे सदश्वान् भूरि दक्षिणान् आजानुलम्ब बाहुः सह महास्कन्धः प्रतापवान् लक्ष्मणानुचरो रामः पृथिवीमन्वपालयतु राघवश्चापि धर्मात्मा प्राप्य राज्यमनुत्तमम् ईजे बहुविधैर्यज्ञैः ससुहृज्ञातिबान्धवः न पर्यदेवन् विधवा न च व्यालकृतं भयम् न व्याधियं भयं वापि रामे राज्यं प्रशासति निर्दस्युरभवल्लोकः नानर्थः कञ्चिदस्पृशतु न च स्म वृद्धा बालानां प्रेतकार्याणि कुर्वते सर्वं मुदितमेवासीत् सर्वो धर्मपरो भवतु राममेवानुपश्यन्तः नाभ्यहिंसन् परस्परम् आसन् वर्षसहस्राणि तथा पुत्रसहस्रिणः निरामया विशोकाश्च रामे राज्यं प्रशासति रामो रामो राम इति प्रजानामभवन् कथाः रामभूतं जगदभूत् रामे राज्यं प्रशासति नित्यपुष्पा नित्यफलाः तरवस्कन्धविस्तृताः काले वर्षे च पर्जन्यः सुखस्पर्शश्च मारुतः ब्राह्मणाः क्षत्रिया वैश्याः शूद्रालोभविवर्जिताः
स्वकर्मसु प्रवर्तन्ते तुष्टा स्वैरेव कर्मभिः आसन् प्रजा धर्मरताः रामे शासतिना मृताः सर्वे लक्षण सम्पन्नाः सर्वे धर्मपरायणाः दशवर्षसहस्राणि दशवर्षशतानि च भ्रातृभिः सहित श्रीमान् रामो राज्यमकारयतु धन्यं यशस्यमायुष्यं राज्ञां च विजयावहम् आदिकाव्यमिदं त्वार्षं पुरा वाल्मीकिना कृतं यः पठेत् शृणुयाल्लोके नरः पापाद् विमुच्यते पुत्रकामस्तु पुत्रान् वै धनकामो धनानि च लभते मनुजो लोके श्रुत्वा रामाभिषेचनम् महीं विजयते राजा रिपुंश्चाप्यधितिष्ठति राघवेण यथा माता सुमित्रा लक्ष्मणेन च भरतेनेव कैकेयी जीवपुत्रास्तथा स्त्रियः भविष्यन्ति सदानन्दाः पुत्रपौत्रसमन्विताः श्रुत्वा रामायणमिदम् दीर्घमायुश्च विन्दति रामस्य विजयं चैव सर्वमक्लिष्टकर्मणः शृणोति य इदं काव्यम् आर्षं वाल्मीकिना कृतम् श्रद्दधानोदितक्रोधः दुर्गान्यतितरत्यसौ समागमं प्रवासान्ते लभते चापि बान्धवैः प्रार्थितांश्च वरान् सर्वान् प्राप्नुयादिह राघवात् श्रवणेन सुराः सर्वे प्रीयन्ते सम्प्रशृण्वताम् विनायकाश्च शाम्यन्ति गृहे तिष्ठन्ति यस्य वै विजयेत महीं राजा प्रवासी स्वस्तिमान् व्रजेत् स्त्रियो रजस्वला श्रुत्वा पुत्रान् सूयुरनुत्तमान् पूजयंश्च पठंश्चेमम् इतिहासं पुरातनम् सर्वपापात् प्रमुच्येत दीर्घमायुरवाप्नुयात् प्रणम्य शिरसा नित्यम् श्रोतव्यं क्षत्रियैर्द्विजात् ऐश्वर्यं पुत्रलाभश्च भविष्यति न संशयः रामायणमिदं कृत्स्नम् शृण्वतः पठतः सदा प्रीयते सततं रामः स हि विष्णुः सनातनः आदिदेवो महाबाहुः हरिर्नारायणः प्रभुः साक्षात् रामो रघुश्रेष्ठः शेषो लक्ष्मण उच्यते कुटुम्बवृद्धिं धनधान्यवृद्धिं स्त्रियश्च मुख्याः सुखमुत्तमं च श्रुत्वा शुभं काव्यमिदं महार्थम्
प्राप्नोति सर्वां भुविचार्थ सिद्धिम् आयुष्यमारोग्यकरं यशस्यं सौभ्रातृकं बुद्धिकरं सुखं च श्रोतव्यमेतन्नियमेन सद्भिः आख्यानमोजस्करमुद्धिकामैः एवमेतत्पुरावृत्तम् आख्यानं भद्रमस्तु वः प्रव्याहरत विश्रब्धं बलं विष्णोः प्रवर्धताम् देवाश्च सर्वे तुष्यन्ति ग्रहणाच्छ्रवणात् तदा रामायणस्य श्रवणात् तुष्यन्ति पितरस्तथा भक्त्या रामस्य ये चेमा संहिता वृषिणा कृता लेखयन्तीह च नराः तेषां वासस्त्रिविष्टपे भक्त्या रामस्य ये चेमा संहिता वृषिणा कृता लेखयन्तीह च नराः तेषां वासस्त्रिविष्टपे रामभद्रमहेश्वासा रघुवीरनृपोत्तमा भोदशास्यान्तकास्माकं रक्षां देहि श्रियञ्च ते इत्यार्षे श्रीमद् रामायणे आदिकाव्ये युद्धकाण्डे श्रीरामपट्टाभिषेको नाम एकत्रिंशदुत्तरशततमः सर्गः श्रीरामस्तुतिः आपदामपहर्तारं दातारं सर्वसंपदा लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् फलश्रुतिः कुटुम्बवृद्धिं धनधान्यवृद्धिं श्रियश्च मुख्या सुखमुत्तमं च श्रुत्वा शुभं काव्यमिदं महार्थं प्राप्नोति सर्वां भुविचार्थसिद्धिं श्रीरामचन्द्रपरब्रह्मणे नमः अथ श्रीवासिष्ठमहारामायणे वाल्मीकीये उत्पत्तिप्रकरणे एकोनसप्ततितमः सर्गः श्रीवसिष्ठ उवाच अथ वर्षसहस्रेण तां पितामह आययौ दारुणं हि तपःसिद्ध्यै विषाग्निरपि शीतलः मनसैव प्रणम्येनम् सा तथैव स्थिता सती को वरः शुच्छमायानम् इति चिन्तान्विता भवतु आस्मृतं प्रार्थयिष्येऽहम् वरमेकमिमं विभुम् अनायसी च स्यामहं जीवसूचिका अस्योत्याद्विविधा सूचिः भूत्वा लक्ष्या विशाम्यहम् प्राणिनां सह सर्वेषां हृदयं सुरभिर्यथा यथाभिमतमेतेन ग्रसेयं सकलं जगतो क्रमेण क्षुद्विनाशाय क्षुद्विनाशः परं सुखम् इति सञ्चिन्तयन्तीं ताम् उवाच कमलालयः अन्या दृश्यास्तथा दृष्ट्वा सरिताभ्ररवोपमम् ब्रह्मोवाच
पुत्री कर्कटिके रक्षक कुलशैलाभ्रमालिके उत्तिष्ठत्वं तु तुष्टोऽस्मि गृहाणाभिमतं वरम्। कर्कट्युवाच भगवन् भूतभव्येश स्यामहं जीवसूचिका अनायसी च विधेर्पयसि चेद्वरम्। श्रीवसिष्ठ उवाच एवमस्त्विति तामुक्त्वा पुनराह पितामहः शूचिकासोपसर्गात्वं भविष्यसि विशूचिका सूक्ष्मया मायया सर्वलोकहिंसां करिष्यसि। दुर्भोजना दुरारम्भाः मूर्खा दुस्थितयश्च ये दुर्देशवासिनो दुष्टाः तेषां हिंसां करिष्यसि। प्रविश्या हृदयं प्राणैः पद्मप्लीहादिबाधनात् वातलेखात्मिका व्याधिः भविष्यसि विशूचिका। सगुणं विगुणं चैव जनमासादयिष्यसि। गुणान्वितचिकित्सार्थं मन्त्रोऽयं तु मयोच्यते। ब्रह्मोवाच हिमाद्रेरुत्तरे पार्श्वे कर्कटी नाम राक्षसी विशूचिकाभिधाना सा नाम्नाप्यन्यायबाधिका। तस्याः मन्त्रः ॐ ह्रीं ह्रां ह्रीं रां विष्णुशक्तये नमः। ॐ ह्रीं ह्रां ह्रीं रां विष्णुशक्तये नमः। ॐ ह्रीं ह्रां ह्रीं रां विष्णुशक्तये नमः। ॐ नमो भगवति विष्णुशक्तिमेनाम्। ॐ हर हर नय नय पच पच मथ मथ उत्सादय उत्सादय दूरे कुरु स्वाहा हिमवन्तं गच्छ जीवा सहा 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 चन्द्रमण्डलगतोऽसि स्वाहा। ॐ नमो भगवति विष्णुशक्तिमेनाम्। ॐ हर हर नय नय पच पच मथ मथ उत्सादय उत्सादय दूरे कुरु स्वाहा हिमवन्तं गच्छ जीवा सहा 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 चन्द्रमण्डलगतोऽसि स्वाहा। ॐ नमो भगवति विष्णुशक्तिमेनाम्। ॐ हर हर नय नय पच पच मथ मथ उत्सादय उत्सादय दूरे कुरु स्वाहा हिमवन्तं गच्छ जीवा सहा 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 चन्द्रमण्डलगतोऽसि स्वाहा। इति मन्त्री महामन्त्रम् यस्य वामकरोदरे
मार्जये दातुराकारं तेन हस्तेन संयुतः हिमशैलाभिमुख्येन विद्रुतान्तां विचिन्तयेत् कर्कटीं कर्कशाक्रन्दां मन्त्रमुद्गरमर्दिताम् आतुरं चिन्तयेच्चन्द्रे रसायनहृदि स्थितम् अजरावरणं युक्तं मुक्तं सर्वाधिविभ्रमैः साधको हि शुचिर्भूत्वा स्वाचान्तः सुसमाहितः क्रमेणानेन सकलाम् प्रोच्छिनत्ति विशोचिकाम् इति गगनगतः त्रिलोकनाथः गगनगसिद्धगृहीता सिद्धमन्त्रः गतः उपगतशक्रवन्द्यमानः निजपुरम् अक्षयम् आयम् उज्ज्वलश्रीः इत्यार्षे श्रीवासिष्ठमहारामायणे वाल्मीकीये उत्पत्तिप्रकरणे विशूचिकामन्त्रकथनं नाम एकोनसप्ततितमः सर्गः अथ क्षमा प्रार्थना यदक्षरपदभ्रष्टम् मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते अथ भगवत्समर्पणम् कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि अथ मङ्गलम् श्रियःकान्ताय कल्याणनिधये निधये धीराम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। ఈ విధంగా ప్రాతకాలంలో యుద్ధకాండలోని పట్టాభిషేక సర్గపారాయణ చేసుకున్నాం। ఈరోజు సాయంత్రం ఇందాక అనుకున్నట్లుగా సుందరకాండలోని మూడవ సర్గపారాయణ చేసుకుందాం। రేపటి రోజున చిత్తభ్రమ నివారణ కొరకు అంటే మనస్సులో యథార్థం గోచరించకుండా ధర్మం గోచరించకుండా సత్యం గోచరించకుండా అహింస గోచరించకుండా శౌచం గోచరించకుండా మిగిలినటువంటి తద్భిన్నమైనటువంటి అధర్మము హింసా మార్గము అశుద్ధి ఇత్యాదులన్నీ కూడాను అనాచారము అవన్నీ కూడా గోచరించటమే చిత్తభ్రమ అంటే। మనస్సులో వేదం చెప్పినట్లుగా శాస్త్రములు చెప్పినట్లుగా పురాణములు ధర్మశాస్త్రములు చెప్పినట్లుగా మనస్సులో ఆలోచన రావాలి। అలా మనస్సులో ఆలోచన వస్తే అది వాక్కు ద్వారా మనం బయటికి ప్రకటించగలుగుతాం, తద్వారా ఆ కర్మను కూడా చేయగలుగుతాం। వేదం కూడా అదే విషయాన్ని చెప్తుంది, యద్ధి మనసాధ్యాయతి తద్వాచా వదతి తత్కర్మణ కరోతి అని। కాబట్టి అన్నిటికీ కూడాను మనస్సే మూలం, అందుకనే మనసోవసే సర్వమిదం బభూవ నాన్యస్య మనోవశమన్వియాయ అని వేదం చెప్తూ సమస్తము కూడా మనస్సుకే అధీనమై ఉన్నది। కాబట్టి అటువంటి మనస్సు నిర్మలంగా పరిశుద్ధంగా ఉండాలి, అది లేకపోవటమే చిత్తభ్రమ। ఎందుకు లేకపోతుంది అంటే మనస్సులో సంప్రదాయ విరుద్ధమైనటువంటి వేద విరుద్ధమైనటువంటి శాస్త్ర విరుద్ధమైనటువంటి ఆలోచనలు చేయటం, హింసా మార్గం అధర్మం ఇటువంటివన్నీ కూడా ఆలోచించటమే చిత్తభ్రమ। ఇటువంటి చిత్తభ్రమ పోవాలి అంటే సుందరకాండలోని 13వ సర్గ పారాయణ చేయాలి। ఆ పారాయణ రేపు ఉదయం చేసుకుందాం। ఆ మినుముల పొడి కలిపినటువంటి అన్నాన్ని ఆ పారాయణ అనంతరం స్వామివారికి నివేదన చేయాలి।
రేపటి రోజున కాబట్టి ఈ రోజున ఈ ప్రాతకాలీన కార్యక్రమాన్ని శ్రీవారికి మంగళ హారతితో పరిపూర్ణం చేసుకుందాం సాయంత్రం 7 గంటలకు మరల పారాయణకు సిద్ధమవుదాం ఓం నమో వెంకటేశాయ ఓం తద్విష్ణోః పరమం పదగుం సదా పశ్యంతి సూరయః దివి వచక్షురా తతం తద్విప్రాసో విపన్యవో జాగృవాగుం సస్సమిందతే విష్ణోర్యత్ పరమం పదం శ్రియకాంతాయ కళ్యాణ నిధయే నిధయేర్థినాం శ్రీ వెంకట నివాసాయ శ్రీనివాసాయ మంగళం మంగళం కోసలేంద్రాయ మహనీయ గుణాత్మనే చక్రవర్తి తనూజాయ సార్వభౌమాయ మంగళం స్వస్తి ప్రజాభ్యః పరిపాలయంతాన్యాయేన మార్గేణ మహీన్ మహిషాః గోబ్రాహ్మణేభ్యః శుభమస్తు నిత్యం లోకాః సమస్తాః సుఖినో భవంతు కాలే వర్షతు పర్జన్యః పృథివీ సస్య శాలినీ దేశోయం క్షోభరహితః బ్రాహ్మణాః సంతు నిర్భయాః అపుత్రాః పుత్రిణః సంతు పుత్రిణః సంతు పౌత్రిణః అధనాః సధనాః సంతు జీవంతో శరణం శతం ఏడుకొండలవాడ వెంకటరమణ గోవింద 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 జై శ్రీరామ్ జై శ్రీరామ్ జై శ్రీరామ్ జై శ్రీరామ్ జై జై శ్రీరామ్ జై జై శ్రీరామ్ జై జై శ్రీరామ్